पुनश्च भूयात् भगवत्यन्ते रतिः प्रसङ्गश्च तदाश्रयेषु महत्सु यामुपयामि सृष्टिम् मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः। राजा पाण्डवेयः परीक्षित तक्षकाख्यात् सर्पात् दंशनं स्वस्मै भविष्यत्येव इति वृत्तान्तमाकर्ण्य तमेनं शापं विरक्तिकारणं मेने। अपि च इमम् अमुं लोकं च विमृश्य कृष्णाङ्घ्रिसेवाम् अभिमन्यमानः अमर्त्यनद्यां गङ्गायाम् उपाविशत्। तत्र महानुभावाः सशिष्याः भुवनं पुनानाः अनेके मुनयः आजग्मुः। अत्रिः वसिष्ठः च्यवनः शरद्वान् अरिष्टनेमिः भृगुः अंगिराः पराशरः विश्वामित्रः परशुरामः उचत्यः गौतमः भरद्वाजः द्वैपायनो व्यासः नारदः अन्ये च देवर्षयः ब्रह्मर्षिवर्याः राजर्षिवर्याः तं प्रदेशम् आजग्मुः। सोऽपि राजा तान् सर्वान् ऋषीन् शिरसा ववन्दे। अपि च एवमाह, अहो वयं धन्यतमाः, सर्वेपि युष्मत्सदृशाः ज्ञानिनः अत्र आगताः विष्णुगाथाः गायत। न केवलम् अस्मिन् जन्मनि किन्तु यां सृष्टिम् उपयामि अन्यान्यपि जन्मानि यान्यहं प्राप्स्यामि तेषु सर्वेषु जन्मसु अनन्ते भगवति रतिः पुनः पुनः आसक्तिः भूयात्। अपि च तदाश्रयेषु तद्भक्तेषु भक्तिरपि भूयात्। तेषां प्रसङ्गः सहवासः अपि पुनः पुनः भूयात्। मैत्र्यस्तु सर्वत्र सर्वेष्वपि जीवेषु मम मैत्री मित्रभावः अस्तु। नमो द्विजेभ्यः। ये द्विजाः ज्ञानिनः वर्तन्ते अस्मिन् लोके तेभ्यः सर्वेभ्योऽपि द्विजेभ्यः नमो नमः। यद्यपि राज्ञः परीक्षितः जन्मान्तरप्राप्तिः नास्ति, इदमेव तस्य चरमं जन्म, तथापि राज्ञा परीक्षिता यः मार्गः प्रदर्शितः तेन मार्गेण सर्वैः अस्माभिरपि अस्मिन् संसारे तातप्यमानैः भगवान् प्रार्थ्येत। भगवतः भक्ताश्च वन्द्येरन्। अतः राजा परीक्षित लोकसंग्रहार्थाय इमां प्रार्थनाम् अस्मै जगते ददाविति चिन्तयामि। अथवा सोऽपि राजा परीक्षित अस्मिन् मनुष्यदेहे वर्तमानः स्वस्य इदम् अन्तिमं जन्म इति ज्ञातुम् अशक्तः एवं प्रार्थयामास मुनीन्। न केवलम् अस्मिन् जन्मनि किन्तु अस्मिन् जन्मनि एव
अन्येष्वपि जन्मसु भगवद्भक्तिः भूयादिति। इयमेव हि प्रार्थना सर्वैः अस्माभिरपि अनुकरणीया। अस्मिन् देहे अस्मिन् काले वर्तमानानां सर्वेषाम् अस्माकं तु कदाचित् भगवद्भक्तिः एवं भगवद्भक्त सहवासः अपि लभ्येते, परन्तु का कथा अन्यस्य जन्मनः? तस्मिन्नपि जन्मनि विशेषतः कलियुगे भगवद्भक्तानां संगः भविष्यतीत्यत्र कथं विश्वासः करणीयः? कथं च इदानीं वर्तमानाः देशकालादिरूपाः अनुकूलविशेषाः तस्मिन्नपि जन्मनि प्राप्स्यन्ते इति सर्वे वयं विश्वसिमः। अतः यदा तु अल्पापि भक्तिः अल्पापि बुद्धिः प्राप्ता, तदैव अन्यस्मै अपि जन्मने काचित् सिद्धता करणीया सर्वैः अस्माभिः। राज्ञे परीक्षिते यः सर्पदंशनशापः प्राप्तः आसीत्, तं शापं दैववशात् सः राजा ज्ञातुं काले ज्ञातुं शक्तः बभूव। परन्तु का कथा अस्माकं? सर्वे वयमपि संसाररूपेण भयंकरेण सर्पेण इदानीं दष्टाः एव। परन्तु सर्पदंशनं प्राप्तम् इति इदं वृत्तान्तमपि अधिगन्तुं न शक्नुमः वयं कृपणाः। राजानं परीक्षितं तु शमीक एव ऋषिः अस्मिन् शापविषये सूचयामास। अपि च तं राजानम् अनेके ऋषयः आजग्मुः। स्वयं शुकः तस्मै भागवतं प्रोवाच। अस्माकं तु दीनानाम् अज्ञानां संसारशापविषये कः सूचयेत्, कः अस्मान् जागरयेत्? के वा ऋषयः कृपाविष्टाः अस्मत्समीपम् आगच्छेयुः? को वा भागवतं भारतं रामायणं वा अस्मान् उद्धर्तुकामः उपदिशेत्? अतः नूनं संसारे वर्तमानाः सर्वेपि अस्मत्सदृशाः जीवाः एतादृशीं प्रार्थनां भगवती कृत्वा अन्यस्मै जन्मने सिद्धाः भवेयुः, अन्यथा नश्येयुरेव नूनम्।